अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। वयं ह्यः कुत्र स्मः वयं का कारिका 113 एकनिमेषः मम एक फोन् आयाति एकनिमेषः 114 आसीत् वा आम् मम लैपटॉप काचित् समस्या अस्ति 114 ओके एतद् इदानीं अस्तु तर्हि तत्र स मनोभावम् आपद्य तेजसा पाकमागतः वायुमाविशति प्राणम् अथासौ समुदीर्यते इति तत्र कथं तस्य प्रक्रियां दर्शयति अर्थात् शब्दस्य उत्पत्तिविषये तस्य प्रक्रियां तत्र दर्शयति तर्हि तस्मिन् विषये वयं ह्यः किञ्चित् तदेव चर्चां कृतवन्तः सः अर्थबोधनेच्छया मनोभावमापद्य एवं पाकमागतः सन् प्राणं वायुम् आविशति अथ असौ प्राणः समुदीर्यते इति तावत्पर्यन्तं वयं ह्यः तत्र चर्चां कृतवन्तः तदनन्तरं पुनः अग्रे तस्य अग्रिम तद् तर्हि वायुः तत्र सः प्राणः प्राणं वायुम् आविशति इति उक्तं प्राणवायुं प्रविशति स प्राणवायुः समुदीर्यते इति उक्तं समुदीर्यते इति तावत्पर्यन्तं वयं तत्र चर्चां कृतवन्तः अर्थात् ऊर्ध्वं गमनाय प्रेर्यते समुदीर्यते इत्युक्ते ऊर्ध्वं गमनाय प्रेर्यते इति उक्तं तावत्पर्यन्तं तदनन्तरं पुनः अग्रिमा प्रक्रिया अस्ति तस्मिन् विषये पुनः अग्रिमा कारिकां पठित्वा वयम् अग्रे गच्छामः कारिकां पठामि अहम् अंतःकरणतत्त्वस्य अन्तःकरणतत्त्वस्य वायुराश्रयतां गतः वायुराश्रयतां गतः तद्धर्मेण समाविष्टः तेजसैव विवर्तते तेजसैव विवर्तते पुनरेकवारम् अंतःकरणतत्त्वस्य अन्तःकरणतत्त्वस्य वायुराश्रयतां गतः वायुराश्रयतां गतः तद्धर्मेण समाविष्टः तेजसैव विवर्तते तेजसैव विवर्तते अस्तु तर्हि तत्र अन्तःकरणतत्त्वस्य वायुः आश्रयतां गतः तद्धर्मेण समाविष्टः तेजसैव विवर्तते इति तेजसैव विवर्तते इति पदच्छेदः पुनरेकवारम् अन्तःकरणतत्त्वस्य वायुः आश्रयतां गतः तद्धर्मेण समाविष्टः तेजसैव विवर्तते इति पदच्छेदः तर्हि अग्रे पुनः किं भवति यदा पूर्वम् उक्तं
तत्र प्राणवायुः समुदीर्यते इति। तर्हि अन्तःकरणतत्त्वस्य इति मनोबुद्ध्यहङ्कारचित्तानि इति अन्तःकरणानि। मनः, बुद्धिः, अहङ्कारः, चित्तम् इति मनोबुद्ध्यहङ्कारचित्तानि अन्तःकरणानि इति भवति। तस्य तत्त्वम् अन्तःकरणतत्त्वम् इति उच्यते। अन्तःकरणतत्त्वस्य इति अन्तःकरणतत्त्वस्य इत्युक्ते अन्तःकरणानां तत्त्वरूपेण यत् ज्ञानमस्ति तत्। कारणं तत्र प्राणवायोः शब्दरूपेण प्रकाशयितुं तेजसः सहायः आवश्यकः, तद्विना तु न भवति। तर्हि तदर्थं तस्य प्रयत्नः भवति अन्तः, तस्मिन् विषये अत्र प्रतिपादयति। तर्हि अन्तःकरणतत्त्वं यदस्ति तस्य आश्रयतां गतः वायुः, अर्थात् अन्तःकरणतत्त्वं नाम एकया दृष्ट्या ज्ञानम्। अन्तःकरणतत्त्वं नाम ज्ञानमस्ति, अन्तःकरणानां तत्त्वं नाम ज्ञानम्। तद् पुनर्गतकारिकायां वयम् उक्तवन्तः। अन्तःकरणं ज्ञाता नाम अन्तःकरणं नाम ज्ञानम् इति वयं गतकारिकायां पूर्वं दृष्टवन्तः। तर्हि तत्र अन्तःकरणतत्त्वं तत्त्वरूपं यत् ज्ञानं तत् किं भवति? तस्य आश्रयतां गतः वायुः, तस्य आश्रयतां गतः वायुः, तस्य ज्ञानस्य आश्रयतां गतः, आश्रयभावं प्राप्तः वायुः, वायुः इति प्राणवायुः, तद्धर्मेण समाविष्टः। तत् प्राणवायुः किं भवति? तत्र यः धर्मः भवति, अर्थात् ज्ञानरूपः धर्मः, तेन सह समाविष्टः भवति। अर्थात् ज्ञानरूपेण धर्मेण सह समाविष्टः भवति प्राणवायुः इत्युक्ते मिलति। प्राणवायुः ज्ञानरूपेण धर्मेण सह समाविष्टः भवति। तर्हि एतद्वयं मिलितम् इदानीं। प्राणवायुः केन सह मिलति? ज्ञानेन सह मिलति, अन्तःकरणतत्त्वेन सह मिलति। अन्तःकरणतत्त्वेन सह मिलितः प्राणवायुः किं भवति? तेजसा एव तत्र तेजसैव शब्दत्वेन विवर्तते। तत्र आन्तरिक तेजः भवति, अग्निः भवति। तेन अग्निना, तेन तेजसा सह तेजसा किं भवति? विवर्तते, शब्दरूपेण बहिरायाति इत्यर्थः। एतत् सर्वम् आन्तरिक प्रक्रिया। तथा एवं तत्र जठराग्नि इति अस्ति। तेजः नाम अन्तः, अग्निः नाम जठराग्नि कारणेनैव जठराग्नि इति तत्र अस्ति। जठराग्नि सहकारेण इत्यर्थः। तत्र पश्यतु, अन्तःकरणतत्त्वस्य इत्युक्ते मनसः इत्यर्थः। अत्र मनसः मुख्यतः अन्तःकरणतत्त्वस्य अथवा ज्ञानस्य मनसः आश्रयतां गतः वायुः। यत्र प्राणवायुः नास्ति तत्र मनः नैव तिष्ठति। यत्र प्राणवायुः अस्ति तत्रैव मनः तिष्ठति। यदा तत्र उदाहरणं तत्र पश्यतु, यथा मृतशरीरे, अतः यथा मृतशरीरे यदा मृतशरीरमस्ति तत्र किं नास्ति? तत्र प्राणवायुः नास्ति। प्राणवायुः नास्ति इति कृत्वा तत्र मनः न भवति। तर्हि यत्र प्राणवायुः अस्ति तत्रैव मनः भवति। अतः प्राणवायुः मनसः आश्रयः। प्राणवायुः मनसः आश्रयः। मनः तत् प्राणवायुं विना स्थातुं न शक्नोति इति। तदेव तत्र आश्रयतां गतः वायुः इति। आश्रयतां गतः इति अर्थात् तत्र ज्ञानस्य आश्रयः नाम एषः वायुः अस्ति गतः। अन्यथा तु आश्रयता अस्ति तत्र। अन्यथा प्राणवायुं विना ज्ञानं वा मनः वा यत्किमपि वा न तिष्ठति। प्राणवायुः तु अत्यन्तं महत्त्वपूर्णं, तद्विना न भवति। तस्यैव उदाहरणं तत्र दत्तं। तस्य कृते तत् उक्तं यथा मृतशरीरे इति। तेन अन्तःकरणतत्त्वस्य मनसः आश्रयतां गतः वायुः। यत्र प्राणवायुः नास्ति तत्र मनः नैव तिष्ठति यथा मृतशरीरे। अतः प्राणवायुः मनसः आश्रयः इत्युच्यते। तद्धर्मेण इत्युक्ते
मनोधर्मेण मनोधर्मेण दाहेन ज्ञानरूपशब्देन वा समाविष्टः तेजसैव जठराग्नि महाकारेण जठराग्नि सहकारेणैव विवर्तते बहिः शब्दरूपः भवति इति बहिः शब्दरूपः रूपेण भवति अर्थात् स वायुः आश्रयतां गतः वायुः शब्दत्वेन विवर्तते इति तस्य जिस्ट् अस्ति सारांशः अर्थात् आश्रयतां गतः वायुः किं भवति शब्दत्वेन विवर्तते शब्दत्वेन विवर्तते कथं शब्दत्वेन विवर्तते तेजसैव तेजसैव इत्युक्ते कः अर्थः जठराग्नि सहकारेण इत्यर्थः तेजसैव इत्यस्य जठराग्नि सहकारेणैव तेजसा एव इति अस्ति जठराग्नि सहकारं विना शब्दरूपेण परिवर्तनं तु न भवति शब्दरूपेण परिवर्तनं न भवति तत्र मनः कायाग्निमाहन्ति इति एकवारं स्मरतु तत्र पाणिनीयशिक्षायाम् अस्ति खलु आत्मा बुद्ध्या समेत्यर्थान् मनो युङ्क्ते विवक्षया मनः किं करोति मनः कायाग्निमाहन्ति अर्थात् जठराग्निम् आहन्ति ततः पुनः शब्दः भवति इति अस्ति तर्हि तत्र एवमस्ति पश्यामः वयं पुनरेकवारं ततः अन्तःकरणतत्त्वस्य मनसः आश्रयतां गतः वायुः इदानीं वायुः मनसः आश्रयतां गतः अस्ति इत्युक्ते तत्र अर्थबोधन इच्छा भवति तत्र वायुः तर्हि वायुः किं करोति वायुः किं करोति मनोधर्मेण सह स वायुः तद्धर्मेण समाविष्टः इत्युक्ते मनोधर्मेण समाविष्टः भूत्वा मनोधर्मः नाम किमस्ति अर्थबोधन इच्छा अस्ति अर्थबोधन इच्छा इति मनोधर्मः तर्हि तेन मनोधर्मेण समाविष्टः भूत्वा किं करोति जठराग्नि सहकारेण अन्तः यद् जठराग्नि भवति तस्य सहकारेण स वायुः अर्थात् इदानीं वायुः मनः इति अर्थात् तत् ज्ञानमेव अस्ति तत् ज्ञानम् इदानीं कुत्र अस्ति तत् ज्ञानम् इदानीं तत्र पूर्वमेव उक्तमस्ति खलु मनोरूपेण परिवर्तते तत् मनोरूपं पुनः कुत्र भवति प्राणवायुं प्रविशति इदानीं प्राणवायुः अस्ति तत् स प्राणवायुः किं करोति तद्धर्मेण मनोधर्मेण तेजसः सहकारेण तेजसः इत्युक्ते जठराग्नेः सहकारेण शब्दरूपेण विवर्तते बहिः शब्दरूपेण भवति इत्यर्थः तर्हि पूर्वं किम् उक्तमासीत् तद्वयं कनेक्ट् करणीयं पूर्वं किमस्ति पूर्वं हृदयान्तराळे यत् ज्ञाता भवति स ज्ञाता अर्थबोधन इच्छया मनोभावम् आपद्यते पूर्वमुक्तं तत् ज्ञाता अथवा ज्ञानं तत् किं भवति मनोरूपम् आपद्यते मनोरूपम् आपद्य किं भवति तत्र तस्य परिपाकः भवति परिपाकः इत्युक्ते मया इदानीं कथम् अर्थबोधनं करणीयम् इति परिपाकः भवति अन्तः अर्थात् मया यत्किमपि उपस्थापनीयं तस्य एकं स्वरूपं भवति तस्य परिपाकः भवति तत् पूर्वम् अक्रमः अस्ति यदा जलकणाः मेघरूपेण परिवर्तन्ते इत्यादिकं वयं पूर्वम् उक्तवन्तः तद्वत् अत्रापि किं भवति तत् पूर्वं भिन्न अक्रमः भवति तस्य परिपाकः भूत्वा सक्रमेण भवति मनसि सक्रमरूपेण भवति तत् किं करोति परिपाकः भूत्वा प्राणवायुं प्रविशति इदानीं प्राणवायुं प्रविशति चेत् प्राणवायुः अस्ति इदानीम् अर्थात् तत् मनोभावम् आपद्य प्राणवायुं प्रविष्टः अस्ति तर्हि स प्राणवायुः इति अस्ति तदेव अन्तःकरणतत्त्वस्य आश्रयतां गतः वायुः इति उक्तमत्र अर्थात् पूर्वकारिकायाः अनुवर्तनम् अस्ति अत्र पूर्वकारिकायाम् उक्तविषयः पुनरत्र एकवारं पुनः आरम्भः अर्थात् पूर्वोक्तसः विषयः मनोभावम् आपद्य प्राणं वायुम् आविशति इति उक्तम् अर्थात् प्राणवायुं प्रविशति उक्तं स प्राणवायुः स कीदृश प्राणवायुः अस्ति इदानीं तस्य वैशिष्ट्यं नाम किमस्ति अन्तःकरणतत्त्वस्य आश्रयता अस्ति
कारण अंतःकरणतत्त्वं ज्ञानं मनोभावं प्राप्य कुत्र इदानीम् आश्रितः अस्ति तस्मिन् प्राणवायौ तस्मात् सः प्राणवायुः आश्रयतां गतः अस्ति कस्य आश्रयतां गतः अस्ति अंतःकरणतत्त्वस्य आश्रयतां गतः अस्ति तर्हि तादृशः वायुः अंतःकरणतत्त्वस्य आश्रयतां गतः प्राणवायुः किं करोति तद्धर्मेण समाविष्टः ज्ञानरूपेण धर्मेण सह इदानीम् एकत्रीभूतः अस्ति ज्ञानरूपेण धर्मेण सह इदानीं तद्वयं मिलित्वा अस्ति तत् प्राणवायुः इति इदानीं सद्य प्राणवायुः किमस्ति मनोरूपधर्ममस्ति मनोधर्म अस्ति तत्र तेन समाविष्टः सः वायुः किं भवति तेजसैव शब्दत्वेन प्रवर्तते तेजसैव इत्यस्य विवरणं करणीयं तेजसैव इत्युक्ते जठराग्नि सहकारेण इत्यर्थः जठराग्निसहकारेण तत्र किं भवति जठराग्निसहकारेणैव तद्विना तु न भवति जठराग्निसहकारेणैव किं भवति विवर्तते बहिः शब्दरूपः भवति इत्यर्थः बहिः तद् शब्दरूपः भवति तस्य इति तस्य आशयः तावदेव तत्र विवरणं करणीयमस्ति तर्हि एवं शब्दः विवर्तितः भवति इति विवर्तते इति पुनरपि विवर्तते इति तस्य प्रयोगः अस्ति तत्र विवर्तते इत्यस्य तत्र एष एव अर्थः तत्र पश्यतु एकवारं विवर्तते तेजसेवेति यथा तत्र पश्यतु तेजसेव इत्यस्य पाके यथा इन्धनं तेजः आश्रयतां प्रतिपन्नं तत्समावेशात् इन्धनरूपतां विहाय तेजोरूपं भवति तथा वायुः स्वरूपहानेन मनोरूपतां प्रतिपद्यते इत्यर्थः मनोरूपतां प्रतिपद्यते इत्यर्थः पश्यतु तत्र पाकसमये इन्धनं भवति इन्धनं यदा ज्वालयति तत् तेजः आश्रयतां प्राप्य इन्धनरूपतां विहाय तेजोरूपं प्राप्नोति यदा वयं पाकं कुर्मः अथवा किं कुर्मः तर्हि तत्र एकम् इन्धनं स्थापयामः तद् इन्धनं ज्वालयामः यदा इन्धनं वयं ज्वालयामः तद् इन्धनं तस्य स्वरूपं त्यजति तस्य स्वरूपं त्यक्त्वा तेजोरूपेण अग्निरूपेण तत् परिवर्तितं भवति यदा वयं ग्यास् उपयोगं कुर्मः तर्हि वयं ग्यास् आन् कृत्वा यदा वयं तद् स्विच् आन् कुर्मः तर्हि किं भवति तद् ज्वलति तेजोरूपतां प्राप्नोति एवमेवम् अत्रापि वायुः किं भवति वायुः स्वरूपहानेन तस्य स्वरूपं तत् पुनः स वायुः स्वं स्वरूपं तत्र तस्य स्वरूपं नष्टं भवति तस्य स्वरूपं पुनः न भवति पुनः किं भवति तत्र यत् स्वरूपं मनसः अस्ति तत् स्वरूपेण बहिरायाति अर्थात् तत्र घटपटादिरूपेण तद् मनसः मनोरूपं प्राप्य तद् बहिरायाति इत्यर्थः तर्हि मनसि यत् रूपमस्ति घटः वा भवतु पटः वा भवतु यदस्ति मनसि तेन रूपेण बहिरायाति एकनिमिषम् ठीक है तर्हि भवतां कोऽपि संशयः अस्ति चेत् प्रष्टुं शक्नुवन्ति अन्यथा वयम् अग्रे गच्छामः तो एतत् वस्तुतः कारिकाद्वयं मिलित्वा चिन्तनीयं तदा स्पष्टता भवति कारण प्रथमकारिकायाम् अर्धभागः अस्ति द्वितीयकारिकायां तस्य अग्रिमभागः अस्ति प्रथमकारिकायां किमस्ति ज्ञाता अर्थबोधन इच्छया मनोरूपम् आपद्यते मनोभावं प्राप्नोति यदा वयं पश्यामः यदा मम किमपि वक्तव्यमस्ति मया तर्हि प्रथमं मम मनसि भवति तदनन्तरमेव तद् परन्तु एतत् सर्वं प्रोसेस् कर्तुम् अधिकसमयस्य आवश्यकता नास्ति एतत् सर्वं शीघ्रं भवति एतत् सर्वं फ्राक्षन् आफ् सेकेण्ड्स् एतत् सर्वम् अन्तः भवति अन्यथा वयं वेगेन वक्तुं न शक्नुमः न एकैकं मनोभावं प्राप्य पुनः जठराग्नि तत्सर्वं न भवति तत्सर्वं वेगेन भवति तत्सर्वं नेचुरल् प्रोसेस् अस्ति तेन कारणेन तद् प्रथमं वक्तव्यं यद् मनसि भवति तद् मनसि यद् भवति तद् वायौ प्रविशति
तद् वायौ प्रविशति, तदनन्तरमेव तद् पुनः शब्दरूपेण बहिरायाति। एतद् वयं चिन्तयामः चेदपि सत्यम् आगच्छति वा। यदा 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 वेणुवादनं कुर्वन्ति चेत् वायुरेव तत्र गच्छति अन्तः, परन्तु तद् बहिरायाति, सप्तस्वरैः बहिरायाति। एवमेवम् अस्माकं मनसि यः भावः भवति सः भावः अतः घटपटादिरूपेण स वायुः उच्चारणकाले बहिरायाति इति तस्य आशयः। तर्हि तत्र तस्य वायुस्वरूपं त्यजति, पुनः तस्य वायुस्वरूपं न भवति, तस्य किं भवति पुनः तत्र घटपटादिरूपेण शब्दत्वं भवति तत्र इति तस्य कथनस्य आशयः। तर्हि स्टेप् अस्ति एवं ज्ञानं पुनः मनः तु वायु किं करोति, जठराग्नि तेजसः सहायः, तदनन्तरं शब्दरूपेण बहिरागमनम् इति 5 स्टेप्स् भवन्ति। प्रथमं ज्ञानं, तज्ज्ञानं पुनः मनोभावं प्राप्नोति, मनोभावं प्राप्य किं भवति, प्राणवायुम् आविशति, प्राणवायुः इदानीं मिक्सप्, प्राणवायुः इदानीं तस्य स्वरूपं त्यक्तवान्, प्राणवायुः इदानीं मनोरूपं प्राप्नोति, मनोरूपं प्राप्य किं भवति, तेजसः सहायेन जठराग्नेः सहायेन बहिरायाति। तर्हि 1 2 3 4 5 इति स्टेप्स् भवन्ति। एवं ज्ञानं शब्दरूपेण परिवर्तते। तत् फस्ट् ज्ञानं, तदनन्तरं मनोभावः, तदनन्तरं प्राणवायु आश्रयणं, तदनन्तरं पुनः जठराग्नेः सहकारः, तदनन्तरं पुनः पञ्चमं स्टेप् अस्ति शब्दरूपेण बहिरागमनम् इति विवर्तते इति 5 स्टेप्स् भवन्ति। एवं ज्ञानं शब्दरूपेण परिवर्तते इति तस्य आशयः। एतावदेव वक्तव्यम्। तत्र अन्तःकरणतत्त्वस्य आश्रयतां गतः वायुः तद्धर्मेण समाविष्टः तेजसैव शब्दत्वेन विवर्तते इति, शब्दत्वेन तेजसैव शब्दत्वेन विवर्तते इति तत्र तस्य पूर्ण अन्वयः भवति। तेजसैव शब्दत्वेन इति अस्माभिः योजितमस्ति, शब्दत्वेन इति तत्र श्लोके नास्ति, शब्दत्वेन इति अस्माभिः योजनीयं। तर्हि शब्दत्वेन इत्युक्ते शब्दरूपेण बहिरायाति, विवर्तते इत्यर्थः। तर्हि तावदेव तत्र वक्तव्यमस्ति। तत्र शारीरिक ऊर्जम् अनन्तरं मानसिकम् ऊर्जम् इति तत्र द्वयमस्ति। तत्र तेजः नाम ऊर्जं, तद् ऊर्जम् आवश्यकम्, ऊर्जः तद् द्वयं भवति, मानसिकं तथा शारीरिकं च। तत्र मानसिकम् ऊर्जा यदस्ति तद् इच्छाशक्त्या किं भवति, वायुना सह मिलित्वा तद् शारीरिक ऊर्जेण सह बहिरायाति, तद् समुदीर्यते इति उक्तं। तदनन्तरं शब्दरूपेण विवर्तते इति आशयः। पठामः, अनन्तरम् अग्रे गच्छामः। अन्तःकरणतत्त्वस्य वायुराश्रयतां गतः तद्धर्मेण समाविष्टः तेजसैव विवर्तते। तदनन्तरं पुनः स एव विषयः पुनः अग्रेपि अनुवर्तते। स एव ज्ञानस्य तत्र शब्दरूपेण परिवर्तनविषये इतोपि एका कारिका अस्ति। स एव किञ्चित् विषये तत्र आवृत्तिः अस्ति। तत्र कथं तत्र पुनरपि किञ्चित् इतोपि किञ्चित् स्पष्टतां करोति। तत्र ज्ञानस्य शब्दरूपेण परिवर्तने स एव विषयः, ज्ञानं कथं शब्दरूपेण परिवर्तते इति। विभज्य स्वात्मनो ग्रन्थीन् श्रुतिरूपै पृथग्विधैः प्राणो वर्णानभिव्यज्य
वर्णेष्वेवोपलीयते वर्णेषु एव वर्णेष्वेवोपलीयते। उपलीयते। पुनरेकवारं तत्र श्लोकः विभज्य स्वात्मनो ग्रन्थीन् विभज्य स्वात्मनो ग्रन्थीन् श्रुतिरूपैः पृथक् पृथक् विधैः प्राणो वर्णानभिव्यज्य प्राणो वर्णानभिवेच्य वर्णेष्वेवोपलीयते वर्णेषु एवोपलीयते। तत्र एवमस्ति विभज्य स्वात्मनः ग्रन्थीन् श्रुतिरूपैः पृथक्विधैः प्राणः वर्णान् अभिव्यज्य वर्णेष्वेव उपलीयते इति। विभज्य स्वात्मनः ग्रन्थीन् श्रुतिरूपैः पृथक्विधैः प्राणः वर्णान् अभिव्यज्य वर्णेष्वेव उपलीयते इति अस्ति। पश्यतु, वायोः स्वरूपं पञ्चवायवः सन्ति। प्राणः, अपानः, समानः, उदानः, व्यानः इति पञ्चवायवः सन्ति तत्र। प्राणः इति, अनन्तरं प्राणः, अपानः, समानः, उदानः, व्यानः इति। महावायु इति भवति। महावायोः पञ्चविभक्तरूपाणि सन्ति एते वायवः पञ्च। एतेषां पञ्चवायूनामपि भिन्नभिन्नस्वभावाः अपि सन्ति। पञ्चवायुना पञ्चस्वभावाः सन्ति। तेषां स्वभावम् आधारीकृत्य प्रयोजनं च स्वीकृत्य एवं पूर्वोक्तप्रकारेण विभक्तमस्ति। तेषां स्वरूपं, तेषां स्वभावः, तेषां प्रयोजनम् एतत् दृष्ट्वा पञ्च वायुरूपेण पूर्वोक्तप्रकारेण एतेषां विभजनं कृतमस्ति। एतत् विभजनं यदस्ति तस्यैव वस्तुतः वदति महावायोः ग्रन्थिभेदनम् इति उच्यते। महावायोः ग्रन्थिभेदनम् इति उच्यते। अर्थात् पूर्वोक्तप्रकारेण महावायोः विश्लेषणम् इत्यर्थः। अर्थात् एकमस्ति तस्य पञ्चरूपेण तस्य विश्लेषणम् इति, तस्य ग्रन्थिभेदनम् इति उच्यते। अर्थात् तेषां वायूनां स्वभावः, अनन्तरं तस्य प्रयोजनं, एतद् आधारेण एवं विभजनं, तदेव ग्रन्थिभेदनम् इति उच्यते। तर्हि तत्र महावायोः प्राणवायुः, प्राणः इति अस्ति खलु प्रथमः, प्राणवायुः उच्चारणावयवानां, वर्णोच्चारणावयवानां कण्ठताल्वादीनां संयोगविभागेभ्यः संकोचविकासेभ्यः वक्तुः इच्छानुसारं ऊर्जेण तत्र तेजसा तत्र किं भवति, अंतःकरणयुक्त ज्ञानं नाना शब्दरूपेण बहिरायाति इत्यर्थः। तदेव किञ्चित् पूर्वोक्तः एव विषयः किञ्चित् इतोपि भिन्नप्रकारेण वदति। तर्हि अन्वयक्रमेण वयं पश्यामः। इति तस्य आशयः कारिकायाः। प्राणः इत्युक्ते प्राणवायुः। अहं पूर्वम् उक्तवान् पञ्चप्राणाः सन्ति, पञ्चवायवः सन्ति, तेषु प्रथमः प्राणवायुः इति उक्तम्। पञ्च तत्र विश्लेषणं, महावायोः विश्लेषणं, महावायोः विश्लेषणे ग्रन्थिभेदने
एकः अस्ति प्राणः, तर्हि सः प्राणवायुः पृथक् विधैः इति उक्तम्। पृथक् विधैः इति तत्र वदति, भिन्नैः इति अर्थः। भिन्नैः, पृथक् विधैः इत्युक्ते अत्र भिन्नैः इत्यर्थः। श्रुतिरूपैः इत्युक्ते श्रवणगोचरैः इति अर्थः। श्रुतिरूपैः इत्युक्ते श्रूयमाणैः ध्वनिभिः इति अर्थः। तर्हि प्राणवायुः पृथक् विधैः अर्थात् भिन्नैः श्रुतिरूपैः श्रूयमाणैः ध्वनिभिः किं करोति? वर्णान् अभिव्यज्य, अर्थात् ध्वनिभिः किम् अभिव्यज्यति? वर्णान् अभिव्यज्यति। तद् कथं? स्वात्मनः ग्रन्थीन् विभज्य वर्णान् अभिव्यज्य इति। प्रथमं स्वात्मनः ग्रन्थीन् विभज्य, वर्णान् अभिव्यज्य वर्णेष्वेव उपलीयते इति तस्य अन्वयः। कथं भवति? सः प्राणः श्रुतिरूपैः स्व आत्मनः ग्रन्थीन् विभज्य, अर्थात् सः शब्दभावः इदानीं रामः वनं गच्छति इति सक्रमः प्रयोगः, तद्वाक्यं। तत्र ग्रन्थिभेदः अस्ति, पूर्वं तथा नासीत्। तस्य अन्तः कथमस्ति, मनसि ज्ञानं कथमस्ति, तत्र भेदः नास्ति। तत्सर्वम् एवं ग्रन्थि अस्ति। ग्रन्थि इति वयं जानीमः, यदा रज्जुः भवति, यदा भवन्तः बहु अधिकं रज्जु गृहम् आनयति किमपि बन्धनार्थं, यदा किञ्चित् कदाचित् तद् एकवारं मिश्रणं भवति चेत् तद् एकं भवति। तदनन्तरं ततः भिन्नभिन्नरूपेण तस्य विश्लेषणं नाम बहु कष्टं भवति। तर्हि शब्दः तु एवं ग्रन्थिरूपेण भवति अन्तः, तर्हि स्वात्मनः ग्रन्थीन् विभज्य, अर्थात् पूर्वं तद् ग्रन्थिरूपेण अस्ति, तदनन्तरं तद् विभज्य वर्ण पद वाक्यरूपेण तद् विभज्य। पूर्वं तु मनसि तु वर्णपदवाक्यभेदः नास्ति, तद् ग्रन्थि अस्ति। प्राणवायुः इदानीं ग्रन्थिरूपेण अस्ति। स प्राणः पृथग्विधैः श्रुतिरूपैः स्वात्मनः ग्रन्थीन् विभज्य किं करोति? अनन्तरं वर्णान् अभिव्यज्य, तदनन्तरं वर्णानाम् अभिव्यञ्जनं करोति। वर्णानां नाम कचटतपायादीनां कवर्गादीन् अभिव्यज्य तत्र प्रकाश्य पुनः किं भवति? तस्मिन्नेव तदुपलीयते। स प्राणवायुः स्वयं प्रकाशितेषु वर्णेषु एव विलयमपि प्राप्नोति। तदेकवारं वर्णस्य उच्चारणानन्तरं तत्र विलयं प्राप्नोति, पुनः समाप्तं भवति। एकवर्णस्य उच्चारणानन्तरं पुनः तन्न तिष्ठति, तद् तत्र विलयं प्राप्नोति इत्यर्थः। तदुच्चारणेन सह, तद्वर्णोच्चारणेन सह तस्य विलयः अपि भवति, पुनः तद् अग्रे न भवति। तावत् तत्र समाप्तं भवति प्राणवायोः अवस्था इति तत्र एवमस्ति। तदर्थमेव तदेव वयं तत्र पाणिनीयशिक्षायां वयं पठितवन्तः। आत्मा तत्र बुद्ध्या समेत्य बुद्ध्यार्थान् समेत्य विवक्षया मनः कायाग्निमाहन्ति इति तत्र उक्तं। मनः कायाग्निमाहन्ति, तद् पुनः किं भवति? मनः कायाग्निमाहन्ति स प्रेरयति मारुतं, तद् वस्तुतः प्राणवायुं प्रेरयति, तत् पुनः शब्दरूपेण तत्र वर्णान् जनयति इति। तर्हि अन्तःकरणरूपम् आत्मा, तद् अर्थबोधन इच्छया मनः सज्जं करोति। तदनन्तरं पुनः जठराग्निम् उद्दीप्य तदनन्तरं वायुं विकासयति। सः वायुः समुदीर्यते, उपरि आगच्छति, संयोगविभागादिकं कृत्वा वक्त्रात् वर्णपदवाक्यरूपेण
बहिरायाति इत्यर्थः। एतदेव वस्तुतः कुत्र उक्तमस्ति पाणिनीयशिक्षायाम् आत्मा बुद्ध्यासमेत्यार्थान् इत्यत्र तत्र एषः एव विषयः उक्तः अस्ति। तर्हि एकवारं तत्र पुनः अन्वयं तस्य पश्यामः। प्राणः नाम प्राणवायुः पृथग्विधैः श्रुतिरूपैः एवमपि वयं कर्तुं शक्नुमः। तस्य अन्वये किञ्चित् परिवर्तनं कुर्मः। प्राणः स्वात्मनः ग्रन्थीन् विभज्य इति करोतु, तर्हि किञ्चित् इतोपि स्पष्टं भवति। अन्वये प्राणः स्वात्मनः ग्रन्थीन् विभज्य पृथग्विधैः श्रुतिरूपैः ध्वनिभिः वर्णान् अभिव्यज्य वर्णेषु एव उपलीयते इति तस्य अन्वयः भवति। प्राणः प्राणवायुः स्वात्मनः ग्रन्थीन् कादि वर्णरूपान् विभज्य, पूर्वं तत्र ककारादि वर्णरूपाः न भवन्ति, तद् मिश्रितं भवति। तस्य ककारादि तत्र कचटपय इति तादृश वर्गरूपेण वर्गाक्षररूपेण वर्णरूपेण कादि वर्णरूपान् विभज्य पृथक् अवस्थाप्य पृथग्विधैः भिन्नैः श्रुतिरूपैः श्रूयमाणैः ध्वनिभिः वर्णान् अभिव्यज्य वर्णान् स्पष्टीकृत्य अथवा वर्णान् प्रकाश्य वर्णेषु एव उपलीयते। वर्णतः पृथक् न तिष्ठति, किन्तु तद्रूप एव भवति इति। तत्र यदा एकवारम् उच्चारणं भवति तर्हि पुनः तस्य शब्दरूपेण तद् बहिरायाति, तदनन्तरं तत्रैव तद् उपलीयते इत्यर्थः। लीनं भवति तत्र इति तस्य श्लोकस्य आशयः। तावदेव तत्र वक्तव्यमस्ति। तर्हि ज्ञानं शब्दरूपेण परिणतः भवति इत्यस्य प्रक्रियां पुनरेकवारं भिन्नैः शब्दैः आचार्यः तत्र प्रतिपादितवान्। तावदेव तत्र पठामः। विभज्य स्वात्मनो ग्रन्थीन् श्रुतिरूपैः पृथग्विधैः प्राणो वर्णानभिव्यज्य वर्णेष्वेवोपलीयते। अस्तु, तत्र इदानीं तत्र आत्माबुद्ध्या समेत्यार्थान् इत्यादि पाणिनीयशिक्षा उक्ता मया तत्रैव अस्ति पुस्तके, भवन्तः द्रष्टुं शक्नुवन्ति। तस्य अर्थः अपि दत्तः अस्ति। आत्मानाम् अन्तःकरणं तस्य तत्र सर्वं विवरणं तत्र दत्तमस्ति, अनन्तरं पठितुं शक्नुवन्ति। अपरं मतं तत्र उपस्थापयति एतस्मिन् विषये, कारणम् अहम् उक्तवान् तत्र मतानाम् उपस्थापनमस्ति अत्र। कारणं तत्र ज्ञानस्य शब्दभावापत्तिविषये तत्र अस्माकम् इदानीं कथमा कारिका अस्ति 116। तर्हि तत्र इतोपि कारिका द्वयमस्ति अस्मिन् विषये चर्चार्थं। 116 अनन्तरं 117 तत्र एकम् अपरं मतम्, इतोपि एकं तृतीयं मतमपि तत्र अस्ति। तत्र इतोपि मतद्वयम् अस्ति। अर्थात् एकं मतम् इदानीं अजस्रवृत्तिर्यः इति एकं मतम् उपस्थापयति, तदनन्तरं पुनः इतोपि एकं मतं तत्र उपस्थापयति, तस्य प्राणे च या शक्तिर् इति। तर्हि तावत्पर्यन्तम् एषः विषयः अनुवर्तते। तर्हि मतान्तरमाह इति तं विषयं वयम् इदानीं पश्यामः। मतान्तरमाह इति कारिका 16:100 इति कारिका तत्र वयम् इदानीं तदपि दृष्ट्वा तदपि पश्यामः। इदानीं कारिकां पठामि, भवन्तः अजस्रवृत्तिर्यः शब्दः सूक्ष्मत्वान्नोपलभ्यते
व्यचनाद्वायुरिव स व्यजनाद्वायुरिव स स्वनिमित्तात् प्रतीयते। स्वनिमित्तात् प्रतीयते। पुनरेकवारम् अजस्रवृत्तिर्यः शब्दः अजस्रवृत्तिर्यः शब्दः सूक्ष्मत्वान्नोपलभ्यते। सूक्ष्मत्वान्नोपलभ्यते। व्यचनाद्वायुरिव स व्यजनाद्वायुरिव स स्वनिमित्तात् प्रतीयते। स्वनिमित्तात् प्रतीयते। अजस्रवृत्तिः यः शब्दः सूक्ष्मत्वात् न उपलभ्यते। व्यजनात् वायुः इव सः स्वनिमित्तात् प्रतीयते इति अस्ति। अजस्रवृत्तिः यः शब्दः सूक्ष्मत्वात् न उपलभ्यते। व्यजनात् वायुरिव स्वनिमित्तात् प्रतीयते इति अस्ति। पदच्छेदः भवति। तत्र एवमस्ति, यः शब्दः अजस्रवृत्तिः भवति। अजस्रवृत्तिः नाम यस्य विच्छेदः एव नास्ति, सः अजस्रवृत्तिः इति उच्यते। बहिः अन्तश्च वर्तमानः अन्तः सञ्कल्परूपः ध्वनिरूपः शब्दः इत्यर्थः। यः शब्दः अजस्रवृत्तिः भवति, सः तस्य विच्छेदः नास्ति। कारणं तस्य सः शब्दतत्त्वं स्फोटं नित्यमस्ति। तस्य अभिव्यञ्जका ध्वनिरपि अत्यन्त सूक्ष्म अस्ति। एषः ध्वनिरूपः शब्दः अजस्रवृत्तिः अस्ति। अर्थात् यः शब्दः ध्वनिरूपः अस्ति। ध्वनिरूपः किमर्थमस्ति? ध्वनिः तस्य अभिव्यञ्जकमस्ति। शब्दस्य अभिव्यञ्जकं ध्वनिः अस्ति। तस्मात् ध्वनिरूपः शब्दः अजस्रवृत्तिः अस्ति। अजस्रवृत्तिः नाम तत्र कोऽपि विच्छेदः तत्र नास्ति इत्यर्थः। इत्युक्ते निरन्तरं तत् तिष्ठति इत्यर्थः। तस्य कुत्रापि विच्छेदः न भवति इत्याशयः। परन्तु तत् सर्वदा प्रतीतिविषयः तु न भवति। तदपि अस्ति। कारणं यदि सर्वम् अजस्रवृत्ति अस्ति, अर्थात् कदापि विच्छेदः नास्ति, इत्युक्ते सर्वदा ध्वनिरूपस्य शब्दस्य प्रतीतिः किमर्थं न भवति इति विषयः। प्रतीतिः न भवति, प्रतीतिविषयः न भवति। प्रतीतिविषयः किमर्थं न भवति इत्यस्य पश्यतु, शब्दः नित्यः। शब्दः नित्यः, तद् ध्वनिरूपः। कारण ध्वनिः तस्य अभिव्यञ्जकमस्ति। तेन कारणेन सः शब्दः ध्वनिरूपः शब्दः भवति, तद् नित्यमस्ति। तर्हि नित्यमस्ति चेत् सर्वदा तस्य प्रतीतिः भवेत्। तद् न भवति। किमर्थं न भवति पश्यामः वयं। तद् एतत् श्रुत्वा तत्र पश्यतु, एकं लघु उदाहरणं वयं तत्र पश्यामः। यदा वायुः, सामान्यवायुः सर्वत्र अस्ति, अन्तरिक्षे सर्वत्र वातावरणे वायुः अस्ति। परन्तु तस्य परमाणवः अत्यन्तसूक्ष्माः। तस्य परमाणवः अत्यन्तसूक्ष्माः इति कृत्वा तत् वस्तुतः प्रतीतिविषयः न भवति। प्रतीतिविषयः न भवति। परन्तु तस्य सत्तायाः प्रकाशनाय यदि किमपि निमित्तं भवति, तदा सः स्पष्टः भवति। यदा उदाहरणं, यदा वयं व्यजनमिति, यदा वयम् अस्माकं फ्यान् उपयोगं कुर्मः, यदा तत् निमित्तं, व्यजनमिति निमित्तं, यदा व्यजनं चालयामः तदा वायोः अनुभवः भवति। तर्हि वायुः पूर्णं नासीत् वा? परमाणवः पूर्वं नासीत् वा? वायुपरमाणवः व्यस्ताः सन्ति एव, पूर्वं सर्वत्र व्याप्ताः सन्ति। परन्तु किं भवति, व्यजनेन
व्यजनेन किं भवति? संहताः भवन्ति, संहताः भवन्ति, संहताः भवन्ति इति कृत्वा तद् वस्तुतः बहिः अनुभववेद्यं भवति, प्रतीतिविषयः भवति इति आशयः तस्य। तदेव यः शब्दः अजस्रवृत्तिः भवति सः सूक्ष्मत्वात् न उपलभ्यते। स ध्वनिरूपशब्दः अजस्रवृत्तिः अस्ति, तत्र विच्छेदः नास्ति, नित्यमस्ति। तथापि सूक्ष्मत्वात् तद् अत्यन्तं सूक्ष्ममस्ति, सूक्ष्मत्वात् न उपलभ्यते, न उपलभ्यते, न प्रतीतिविषयः भवति इत्यर्थः। न उपलभ्यते इत्युक्ते न प्रतीतिविषयः भवति इत्याशयः। किन्तु व्यजनाद् वायुरिव, यदा एक पंखा भवति, व्यजनं भवति, तस्मात् यदा वायुः आयाति, वायोः प्रतीतिः भवति, वायोः अनुभवः भवति, तद्वत्। किन्तु व्यजनात् वायुरिव सः स्वनिमित्तात् प्रतीयते। शब्दस्य निमित्तं हेतुः, निमित्तहेतोः नाम उच्चारणहेतोः। यदा उच्चारणं भवति तदा तस्य अनुभवः भवति, तस्य प्रतीतिः भवति। तावत्पर्यन्तं शब्दः तु अस्ति एव, शब्दः ध्वनिरूपः शब्दः तु वर्तते एव, परन्तु तस्य प्रतीतिः न भवति। प्रतीतिः कदा भवति? यदा उच्चारणं करोति तन्निमित्तं। यदा वा पंखा यदा अथवा व्यजनं वयं चालयामः तन्निमित्तं, तेन निमित्तेन वायोः प्रतीतिः भवति। यथा यथा व्यजनचालनेन वायोः प्रतीतिः भवति, व्यजनचालनेन वायोः प्रतीतिविषयः भवति, तद्वत् उच्चारणेन उच्चारणनिमित्तम्, उच्चारणं तस्य निमित्तं, प्रतीति हेतु अस्ति, तत् प्रतीतेः हेतु, प्रतीतेः हेतु अस्ति उच्चारणं। तर्हि उच्चारणनिमित्तेन, उच्चारणमिति निमित्तम्, अर्थात् तदेव स्वनिमित्तात् इति। स्वनिमित्तात् इत्युक्ते शब्दस्य निमित्तं नाम किमस्ति? तत्र प्रकाशननिमित्तं नाम उच्चारणं। स्वनिमित्ता शब्दस्य निमित्तात् हेतु हेतुरूपेण बुद्धेः विषयः भवति इत्यर्थः। बुद्धेः विषयः भवति इति। तत्र किमस्ति? पूर्वमस्ति, नास्ति इति न, पूर्वं तु अस्ति एव, परन्तु किमस्ति? तस्य प्रकाशन प्रतीतिः न भवति, वायोरिव। यदा निमित्तं भवति तदा निमित्तं यदा भवति तदा तस्य प्रतीतिः भवति इति आशयः। इति तावत् तत्र अधिक विषयः नास्ति, तावदेव तत्र वक्तव्यमस्ति। अजस्रवृत्तिर्यः शब्दः, यः शब्दः अजस्रवृत्तिः भवति सः सूक्ष्मत्वात् न उपलभ्यते। किन्तु किन्तु इति तत्र नास्ति, अस्माभिः योजनीयं। किन्तु व्यजनात् वायुरिव सः स्वनिमित्तात् प्रतीयते इत्यर्थः। इति तावदेव वक्तव्यमस्ति। पठामः। अजस्रवृत्तिर्यः शब्दः, अजस्रवृत्तिर्यः शब्दः सूक्ष्मत्वान्नोपलभ्यते, सूक्ष्मत्वान्नोपलभ्यते। व्यजनाद् वायुरिव सः, व्यजनाद् वायुरिव सः स्वनिमित्तात् प्रतीयते। स्वनिमित्तात् प्रतीयते। अस्तु, पश्यामि इदानीं।